ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे भुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नः पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषतो गावो दोग्धा गोपालनन्दन पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैर्ननदि कैवर्तगः केशव पाराशर्यवचः सरोजममलं गीतार्थगन्तोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद् भारतपङ्कजं कलिमल प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। सर्वेषां नमस्काराः। वयं बहु कालात् पूर्वमेव एतस्य अध्यायस्य आरम्भं कृतवन्तः। तदनन्तरं भिन्नभिन्नकारणैः इदानीं किञ्चित्
विलम्बः जातः, किन्तु अधुना वयम् अनुवर्तयामः। 14 अध्यायः एव वयं पठितवन्तः। तत्र बहून् श्लोकान् वयं पठितवन्तः। अहं चिन्तयामि भवन्तः सर्वे स्मरन्ति, नो चेत् तत्र अवशिष्टश्लोकानां यद्यद् यूट्यूब् मध्ये न स्थापितं तत्सर्वम् अद्य वयं स्थापयामः। तत् भवन्तः श्रोतुं शक्नुवन्ति अग्रे। कारणं वयम् अग्रे गच्छामः चेत् एव इदानीं किञ्चित् एतत् समापयितुं शक्नुमः, नो चेत् पुनः पुनः अस्माकम् आरम्भस्थाने एव तिष्ठति। तस्मात् वयं किञ्चित् अग्रे गच्छामः। यत् पूर्वतनं यदस्ति तद् कृपया भवन्तः तत्र यूट्यूब् मध्ये एव शृण्वन्तु। सर्वमपि तत्र स्थापयामः, इत्युक्ते 17 पर्यन्तं वयं तत्र स्थापयितुं शक्नुमः। इदानीम् 18 श्लोकः तदेव अधुना अस्माभिः पठनीयः अस्ति। इदानीम् अहं तस्य शेर् करोमि, भवन्तः अपि तत् पश्यन्ति इति मन्ये। सम्यक् द्रष्टुं शक्नुवन्ति वा? कोऽपि एकः? आं महोदय। उत्तमम्। इदानीं वयं श्लोकं पठामः। यदा यदा वयम् अनुवर्तनं कृतवन्तः तादृशरीत्या एव अग्रे गच्छामः। प्रथमं श्लोकं पठामः, अनन्तरं पदच्छेदः करणीयः, तदनन्तरं पदपदार्थं पश्यामः, तदनन्तरम् अन्वयः, अनन्तरं सामान्यार्थः, अनन्तरं शाङ्करभाष्ये भगवत्पादैः किम् उक्तमस्ति तदपि वयं विचारयामः। इदानीं श्लोकं पठामः। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तस्था अधो गच्छन्ति तामसाः। बहु सरलमस्ति, किन्तु विशेषतया चिन्तनसमये एव अवगमनार्थं किञ्चित् समयः आवश्यकः। सामान्यतया ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तस्थाः जघन्यगुणवृत्तस्था अधो गच्छन्ति तामसाः। सर्वे मिलित्वा पठामः। भवन्तः म्यूट् मध्ये सन्ति तदापि पठन्तु। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तस्था अधो गच्छन्ति तामसाः। सर्वे इदानीं पठितुं शक्नुवन्ति इति अहं चिन्तयामि। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति तामसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। पदच्छेदः। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति
राजसाः तत्र किमपि करणीयं नास्ति सत्त्वस्था इति अस्ति तत्र विसर्गः भवति पदच्छेदसन्दर्भे ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधः गच्छन्ति तामसाः जघन्यगुणवृत्तिस्थाः अधः गच्छन्ति तामसाः ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः पठितवन्तः पदच्छेदं कृतवन्तः पदार्थः ऊर्ध्वम् ऊर्ध्वलोकम् इत्यर्थः स्वर्गादि ऊर्ध्वलोकम् ऊर्ध्वं गच्छन्ति ते तत्र प्राप्नुवन्ति इत्यर्थः ऊर्ध्वं गच्छन्ति उपरि गच्छन्ति उपरि विद्यमान लोकं गच्छन्ति कुत्र स्वर्गादि लोकं गच्छन्ति सत्त्वस्थाः सत्त्वगुण आधारिताः ये सत्त्वगुणसम्पन्नाः सन्ति सत्त्वस्थाः इत्युक्ते सत्त्वगुणानुसृतं ये जीवनं कृतवन्तः ते सत्त्वगुण आधारिताः ते ऊर्ध्वं गच्छन्ति मध्ये तिष्ठन्ति इति अस्ति किल मध्ये मध्यमलोके अर्थात् मनुष्यलोके इत्यर्थः अत्र भिन्नभिन्नसङ्कल्पाः सन्ति एकं तु मध्ये भूमिः तिष्ठति उपरि किं भूः भुवः स्वः एवमस्ति किल भूर्भुवः स्वः इति वयं गायत्री मन्त्रे वदामः उपरि विद्यमानलोकाः अधः अतलं वितलं सुतलं तलातलं पातालम् इति अधः सन्ति उपरि अपि सप्तलोकाः अधः अपि सप्तलोकाः मध्ये भूमि मध्ये मनुष्यलोकः तिष्ठन्ति मध्ये मनुष्यलोकाः तिष्ठन्ति स्थिताः भवन्ति तत्र राजसाः इत्युक्ते रजोगुणयुक्ताः गुणत्रय विभागयोगः एव किल तत्र गुणत्रयविषये एव वदन्ति तत्र तादृशाः के इति उक्तवन्तः प्रथमम् इत्युक्ते सत्त्वगुणः इत्युक्ते कीदृशं भवति सत्त्वगुणयुक्ताः रजोगुणयुक्ताः कीदृशाः भवन्ति तमोगुणयुक्ताः कीदृशाः भवन्ति अग्रे तेषां जीवने किं किं भवति इति अत्र विवरणं कुर्वन्ति तत्र वदति ऊर्ध्वं गच्छन्ति सत्त्वस्थाः सत्त्वगुणाधारितजीवनं ये कृतवन्तः ते स्वर्गादि ऊर्ध्वलोकं प्रति गच्छन्ति भूः भुवः स्वः महः जनः तपः सत्यम् इत्यादि लोकाः सन्ति तत्र स्वर्गादि लोकाः इत्यपि वदन्ति तत्र स्वर्गं गच्छन्ति ते रजोगुणयुक्ताः रजोगुण अनुसृतं जीवनं ये कृतवन्तः ते कुत्र भवन्ति मनुष्यलोके तिष्ठन्ति मध्यलोके तिष्ठन्ति जघन्यगुणवृत्तिस्थाः इत्युक्ते तमसः कार्यरूपं यद् निद्रा आलस्यम् इत्यादि स्थिताः तमोगुणयुक्ताः इत्युक्ते कीदृशाः इति पूर्वम् एव उक्तवन्तः अत्र पुनः वदति जघन्यगुणवृत्तिस्थाः इत्युक्ते तमसः कार्यरूपं किं किम् अस्ति निद्रा आलस्यं जटत्वम् एतत् सर्वमस्ति इत्यादिषु स्थिताः अधः ते अधोलोकं गच्छन्ति इत्युक्ते
तेषां जन्म कथं भवति कीटः पशुः इत्यादि नीचयोनिषु जन्मं प्राप्नुवन्ति उत नरकं गच्छन्ति प्राप्नुवन्ति तामसाः तमोगुणयुक्ताः तामसाः इत्युक्ते तमोगुणयुक्ताः एतदेव तस्य पदपदार्थः अस्ति अनन्तरम् ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः सत्त्वस्था अन्वयः सत्त्वस्थाः ऊर्ध्वं गच्छन्ति राजसाः मध्ये तिष्ठन्ति जघन्यगुणवृत्तिस्थाः जघन्यगुणवृत्तिस्थाः इत्युक्ते तामसाः अधः गच्छन्ति इति उक्तवन्तः अनन्तरं सामान्यतया तस्य अर्थः ये तावत् सत्त्वगुणयुक्ताः ते ऊर्ध्वं लोकम् अर्थात् स्वर्गलोकं प्राप्नुवन्ति सुखमनुभवन्ति इत्यर्थः ये च रजोगुणे विराजमानाः ते तावत् मध्यलोकम् अर्थात् मनुष्यलोके एव पुनः जन्म प्राप्नुवन्ति ते अत्रैव जन्म प्राप्नुवन्ति जन्म इति नपुंसकलिङ्ग अस्ति तस्मात् जन्मम् इति लिखितं न जन्म जन्मनि जन्मानि इति अस्ति तत्र ते अत्रैव जन्म प्राप्नुवन्ति तमोगुणस्य लक्षणीभूताः निद्रा प्रमादः इत्यादिषु ये मग्नाः ते तावत् कीटः पशुः इत्यादि नीचयोनिषु जन्म प्राप्नुवन्ति उत नरकं गच्छन्ति इति अर्थः सामान्यतया व्यक्ततया भवति अर्थं तात्पर्यं वयम् अत्र दृष्टवन्तः ये तावत् सत्त्वगुणयुक्ताः ते ऊर्ध्वं लोकम् अर्थात् स्वर्गलोकं प्राप्नुवन्ति इत्युक्ते सत्त्वगुणानुसृतजीवनं ये कृतवन्तः ते स्वर्गं प्राप्नुवन्ति ते सुखम् अनुभवन्ति ते स्वर्गादिसुखादिषु तेषां जन्म भवति ये च रजोगुणे विराजमानाः ते तावत् मध्यलोकम् अर्थात् मनुष्यलोके एव तिष्ठन्ति ते पुनः अपि अत्रैव जन्म प्राप्नुवन्ति तमोगुणस्य लक्षणीभूताः इत्युक्ते तमोगुणस्य लक्षणं पूर्वमुक्तमस्ति निद्रा प्रमाद आलस्य जडात्वम् इत्यादिषु ये मग्नाः ते तावत् कीटः पशुः इत्यादि योनिषु जन्म प्राप्नुवन्ति तेषां तादृशरीत्या जन्म भवति अथवा नरकं गच्छन्ति इत्यर्थः दुःखमय स्थानं ते प्राप्नुवन्ति इत्यर्थः सामान्यतया वयं तात्पर्यमपि दृष्टवन्तः अग्रे शङ्कर भगवत्पादैः किमुच्यते इति वयं पश्यामः इत्युक्ते तस्य शाङ्कर भाष्यं पश्यामः ऊर्ध्वं गच्छन्ति इत्युक्ते सम्यक् यद् अस्माभिः अत्र लिखितमस्ति तादृशमेव आचार्यैः अपि उक्तमस्ति ऊर्ध्वं गच्छन्ति देवलोकादिषु उत्पद्यन्ते के सत्त्वस्थाः सत्त्वगुणवृत्तस्थाः मध्ये तिष्ठन्ति इत्युक्ते मनुष्येषु उत्पद्यन्ते राजसाः जघन्यगुणवृत्तस्थाः जघन्यश्च असौ गुणश्च जघन्यगुणः इत्युक्ते तमः तस्य वृत्तं निद्रा आलस्यादि तस्मिन् स्थिता जघन्यगुणवृत्तस्थाः मूढाः इति अर्थः अधः गच्छन्ति पश्वादियोनिषु उत्पद्यन्ते ते कुत्र जन्म प्राप्नुवन्ति इति आचार्यः अत्र वदति समानतया अत्र तात्पर्यरूपेण वयं किं दत्तवन्तः तदेव तत्रापि लिखितमस्ति पुरुषस्य प्रकृतिस्थरूपेण मिथ्याज्ञानेन युक्तस्य भोग्येषु गुणेषु सुखदुःखमोहात्मकेषु
सुखी दुःखी मूढः अहम् अस्मि इति एवं रूपो यः संगः तत्कारणं पुरुषस्य सदसद्यो निजन्म प्राप्तिलक्षणस्य संसारस्य इति समासेन पूर्वाध्याये यत् उक्तं पूर्वाध्याये विवरणं कृतवन्तः त्रयोदशः अध्याये 21तमः श्लोकः तत् इह सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः इति अत्रापि उक्तम् अस्मिन् अध्याये 5 श्लोके अपि एतद् उक्तमासीत् इत्यतः आरभ्य गुणस्वरूपं गुणवृत्तं स्ववृत्तेन च गुणानां बन्धकत्वं गुणवृत्तनिबन्धश्च पुरुषस्य या गतिः इति एतत् सर्वं मिथ्याज्ञानमूलं बन्धकारणं विस्तरेण उक्त्वा अधुना सम्यक् दर्शनात् मोक्षो वक्तव्यः इत्यतः आह भगवान् इति शाङ्करभाष्यम् इत्युक्ते किम् अत्र मिथ्याज्ञानकारणेन तदेव मूलं जीवात्मा सुख दुःख मोहात्मक विषयेषु अहं सुखी अहं दुःखी अहं मूढः इत्यादि अनुभवं ते प्राप्नोति तेन कारणेन परस्परसङ्गः अथवा बन्धः एतत् सर्वम् उत्कृष्ट निकृष्ट स्थानेषु जन्म प्राप्ति कारणं भवति इत्युक्ते संसारस्य संपूर्ण कारणमेव तत्र 13 अध्याये 21तमः श्लोके उक्तमस्ति एतत् सर्वं संक्षेपेण तत्र उक्तमस्ति तदेव अत्र सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः इति अस्मिन् अध्याये 14 अध्याये तत्र कुत्र उक्तमस्ति 5 श्लोके अपि वयम् एतत् दृष्टवन्तः अथवा ततः आरभ्य 5 श्लोकतः आरभ्य 18 श्लोकः एषः एतावत् पर्यन्तं सविस्तरं तदनुसृत कर्म तदनुसृत बन्धः एकैकगुणस्य आगमनं कथं भवति गुणानुसृतं कथं सः भविष्यति बुद्धः एकः भवति चेत् तस्य कीदृशी गतिः भवति मिथ्याज्ञानकारणेन कथं बन्धः भवति एतत् सर्वम् अत्र विवृणोति एतदनन्तरं सम्यक् दर्शनेन परमार्थज्ञानेन मोक्षं कदा प्राप्नोति इति अग्रे विवरणं करोति तदर्थमेव सत्त्वगुणः रजोगुणः तमोगुणः तदनुसृत जीवनं तेन किं किं भवति एतत् सर्वम् अस्मिन् अध्याये 18 श्लोकपर्यन्तं विशिष्य 5 श्लोकतः आरभ्य एकैकगुणस्य अपि कीदृशजीवनं भवति इति सः किं प्राप्नोति इति सर्वम् उक्त्वा अग्रे मोक्षविषये वक्तुम् आरम्भं करोति इति सविस्तरं शाङ्करभाष्ये आचार्यैः तस्य विवरणं कृतमस्ति तदपि वयं दृष्टवन्तः तदा वयम् अग्रिमं श्लोकं पठामः मोक्षविषये किं वदति इति वयं तत्र पश्यामः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति नान्यं गुणेभ्यः कर्तारं
യഥാ ദ്രഷ്ടാനുപശ്യതി ഗുണേഭ്യശ്ച പരം വേത്തി മദ്ഭാവം സോധിഗച്ഛതി. സർവേ മിലിത്വാ വയം പഠാമഃ. നാന്യം ഗുണേഭ്യ കർത്താരം യഥാ ദ്രഷ്ടാനുപശ്യതി ഗുണേഭ്യശ്ച പരം വേത്തി മദ്ഭാവം സോധിഗച്ഛതി. സർവേ പഠിതും ശക്നുവന്തി ഇതി ചിന്തയാമി. സ്വയം പഠിത്വാ പശ്യന്തു. ഇദാനിം പദച്ഛേദഃ. ന അന്യം നാന്യം ഗുണേഭ്യഃ കർത്താരം യദാ ദ്രഷ്ടാനുപശ്യതി. ദ്രഷ്ടാ അനുപശ്യതി. ന അന്യം ഗുണേഭ്യഃ കർത്താരം യദാ ദ്രഷ്ടാ അനുപശ്യതി. ഗുണേഭ്യഃ ഗുണേഭ്യശ്ച ഗുണേഭ്യഃ ച പരം വേത്തി മദ്ഭാവം സോധിഗച്ഛതി സഹ അധിഗച്ഛതി. സോധിഗച്ഛതി സഹ അധിഗച്ഛതി. ന അന്യം ഗുണേഭ്യഃ കർത്താരം യദാ ദ്രഷ്ടാ അനുപശ്യതി ഗുണേഭ്യഃ ച പരം വേത്തി മദ്ഭാവം സഹ അധിഗച്ഛതി ഇതി പദച്ഛേദഃ. പദാർത്ഥഃ ന അന്യം അന്യേഷു ഇത്യേവ അർത്ഥഃ. ഇത്യുക്തെ ഗുണത്രയേഷു ഗുണേഭ്യഃ അന്യം ഇത്യർത്ഥഃ. ഗുണേഭ്യഃ ഇത്യുക്തെ കിം കിം? സത്വരജസ്തമോ ഗുണാഃ. ഗുണത്രയേഷു കർത്താരം കർത്താ തദ് യഃ കരോതി ഇതി ഭാവഃ സഃ ഏവ കർത്താ. യദാ യസ്മിൻ സമയേ ദ്രഷ്ടാ അനുപശ്യതി വീക്ഷണം കരോതി സഹ പശ്യതി ഇത്യർത്ഥഃ. സഹ തസ്യ വീക്ഷണം കരോതി. ഗുണേഭ്യഃ ഗുണത്രയേഷു ച പരം തതോപി അഗ്രേ സച്ചിദാനന്ദ ഗുണസ്വരൂപം ഇത്യർത്ഥഃ. സച്ചിദാനന്ദ സത്ത് ചിത്ത് ആനന്ദം തത് ത്രയമപി വിദ്യമാന ഗുണസ്വരൂപം വേത്തി തത്വം ജാനാതി സഹ സച്ചിദാനന്ദം പ്രാപ്നോതി. സച്ചിദാനന്ദ ഗുണസ്വരൂപം യദസ്തി തത് സഹ ജാനാതി ഇത്യുക്തെ സഹ അനുഭവതി സഹ തത് പ്രാപ്നോതി. മദ്ഭാവം തദേവ ഭഗവതഃ ഭാവഃ മമ സ്വരൂപം സഹ അധിഗച്ഛതി സഹ പ്രാപ്നോതി. അധിഗച്ഛതി ഇത്യുക്തെ സഹ പ്രാപ്നോതി ഇതി പദപദാർത്ഥഃ. അന്വയഃ യദാ ദ്രഷ്ടാ ഗുണേഭ്യഃ അന്യം കർത്താരം ന അനുപശ്യതി ഗുണേഭ്യഃ പരം ച വേത്തി സഹ മദ്ഭാവം അധിഗച്ഛതി. സമ്യക് ഉക്തവാൻ. നാന്യം ഗുണേഭ്യഃ കർത്താരം യദാ ദ്രഷ്ടാനുപശ്യതി ഗുണേഭ്യശ്ച പരം വേത്തി മദ്ഭാവം സോധിഗച്ഛതി. യദാ ദ്രഷ്ടാ ഗുണേഭ്യഃ അന്യം കർത്താരം ന പശ്യതി ഗുണേഭ്യഃ പരം ച വേത്തി സഹ മദ്ഭാവം അധിഗച്ഛതി ഇതി അന്വയഃ. താത്പര്യം കിമസ്തി? യദാ ദ്രഷ്ടാ ഇത്യുക്തെ മനുഷ്യഃ ഉത ജീവഃ ജീവാത്മാ ഇത്യർത്ഥഃ. തത്ര അവഗച്ഛതി യത് സർവമപി കാര്യം ഗുണാനാം ഇത്യുക്തെ ഗുണത്രയാണാം ഏവ അവസ്ഥാന്തര രൂപം. അഹം താവത് തത് അതിരിക്തഃ തദാ സഹ പരമം മദ്ഭാവം അവഗച്ഛതി. സമഗ്രം അത്ര വിദ്യമാനം സർവമപി ഗുണത്രയ ആധാരേണ സംഭവതി. തതഃ അവസ്ഥാന്തരം രൂപം ഏവ മമ അസ്തി ഇതി യഃ അവഗച്ഛതി അഹം താവത് തത് അതിരിക്തഃ ഇതി യഃ അവഗച്ഛതി തദാ സഹ പരമം മദ്ഭാവം അവഗച്ഛതി. തദാ സഹ പരമാത്മനഃ
स्वरूपं सः अवगच्छति। इत्युक्ते जीवात्मा परमात्मरूपेण कदा परिवर्तनं भवति इति वदति। जीवात्मा अपि परमात्मा अपि सर्वमपि एवमेव, किन्तु तस्य अवगमनं, जीवात्मा अस्ति खलु, तस्य अवगमनं कदा भवति? अहं गुणत्रयातिरिक्तः, एतत् सर्वमपि अत्र किं किं सम्भवति, सत्त्व रजोस्तमो गुणकारणेन एव एतत् सर्वमपि अहम् अनुभूतवान् इति सम्पूर्णम् अवगत्य गुणत्रयाणामेव अवस्थान्तरं रूपम् अहं तावत् इति सम्यक् ज्ञात्वा ततः अतिरिक्तः तदा सः परमं मद्भावम् अवगच्छति। ततः अतिरिक्तः यदा भवति, ततोपि उपरि सः यदा गच्छति, ततोपि उपरि तस्य ज्ञानं यदा भवति, तदा जीवात्मा इति पृथक् न तिष्ठति, परमात्मनि तद् लयं प्राप्नोति, मोक्षं प्राप्नोति, भगवति सायुज्यं प्राप्नोति इत्यर्थः। सामान्य अर्थः तस्य। गुणत्रयाणां विषये यदा सः अवगच्छति, मम यद्यद् अहम् अनुभूतवान् एतत् सर्वम् एतेन कारणेन इति सः यदा अवगच्छति, तदा सः किं चिन्तयति? अहम् एतस्य अधीनः न, अहम् इतोपि उपरि एव मम स्थानम्, अहम् अतिरिक्तः अस्मि इति सः अवगच्छति। तदा तस्मिन्नेव क्षणे सः परमात्मा ज्ञानं सः प्राप्नोति। परमात्मा इति अहं परमात्मा एव इति अनुभवं सः प्राप्नोति इति तस्य अर्थः। वयं सामान्यतया अवगतवन्तः इति चिन्तयामि। आचार्यैः किम् उक्तम् अस्ति इति वयं पश्यामः। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं कार्यकरण विषयाकार परिणतेभ्यो इति तेन उक्तमस्ति। न अन्यम् इत्युक्ते गुणेभ्यः कर्तारम् अन्यं यदा द्रष्टा विद्वान्, द्रष्टा इत्युक्ते अत्र विद्वान् ज्ञानी, सन् सः अनुपश्यति गुणाः एव सर्वावस्थाः सर्वकर्मणां कर्तारः इति एवं पश्यति। गुणेभ्यश्च परं गुणव्यापार साक्षिभूतं वेत्ति मद्भावं मम भावं स द्रष्टा अधिगच्छति इति शाङ्करभाष्यं। किं किम् उक्तवान्? शरीरेन्द्रिय विषय रूपेण यद्यद् वयम् अत्र पश्यामः इत्युक्ते ततः अन्यं कर्ता इति वयं यद् पश्यामः, तत्सर्वमपि द्रष्टा इत्युक्ते साक्षी तत्सर्वमपि न अनुभवति। एतत् सर्वं गुण आश्रयं प्राप्नोति। इत्युक्ते त्रिगुणा सन्ति किल, सत्त्वरजस्तमो गुणानाम् आधारेण सः चिन्तयति, अथवा तदेव अहम् इति विचिन्त्य एव सः एतत् सर्वम् अनुभवति। सर्वावस्थासु सर्वविध कर्म सन्दर्भे अपि कर्ता यः अस्ति सः गुणव्यापाराणां साक्षी रूपेण तिष्ठति चेत् गुणानामपि उपरि एव मम स्थानम् इति सः यदा अवगच्छति, सः ज्ञानं प्राप्नोति। तदा द्रष्टा स्वस्य भगवतः भावं प्राप्नोति, भगवतः स्वरूपं प्राप्नोति इति तत्र शाङ्करभाष्ये भगवता उक्तमस्ति। किं किमस्ति? कार्यकरण विषयाकार परिणतेभ्यो गुणेभ्यः कर्तारम् अन्यं यदा दृष्टा, कर्तारम् इत्युक्ते यः करोति सः,
तम अन्यः इति यदा पश्यति, कः तादृशं पश्यति? विद्वान् कार्यकरण विषयाकार परिणतेभ्यो गुणेभ्यः स्वम् इत्युक्ते कर्तारम् अन्यं यदा द्रष्टा विद्वान् पश्यति, गुणाः एव सर्वावस्थाः सर्वकर्मणां कर्तारः इति एवं पश्यति। सः किं पश्यति? गुणाः एव सर्वकर्मणाम् अपि कर्तारः, सर्वकार्याणि अपि अनुभवति। तस्य कारणं किमस्ति? गुणाः एव। गुणत्रयातीत चिन्तनं नास्ति तत्र, गुणत्रयानुसृत चिन्तनकारणेनैव एवं पश्यति। गुणेभ्यः परं गुणव्यापार साक्षीभूतं वेत्ति। गुणानां स्थानम् अतिरिच्य इत्युक्ते ततोपि उपरि स यः वेत्ति इत्युक्ते यः अवगच्छति, गुणव्यापार साक्षीभूतः भवति। एतत् सर्वं साक्षिरूपेण यः पश्यति, सः किं पश्यति? सः किम् अवगच्छति? मद्भावं, मम भावम् इत्युक्ते भगवतः स्वरूपं, भगवतः भावं सः द्रष्टा अधिगच्छति, सः अपि मद्भावं प्राप्नोति, सः भगवान् एव भविष्यति इत्युक्तः। मनुष्यः एव तद् स्थानं प्राप्तुं शक्नोति। एतत् कथम् अधिगच्छति, कथं प्राप्नोति इत्येव अग्रिमश्लोके वदति। इत्युक्ते 20तमश्लोके तद् कथं प्राप्नोति इति वदति। वयं तद् पश्यामः। गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान्, गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान्, जन्म मृत्यु जरा दुःखैर् विमुक्तो अमृतमश्नुते। विमुक्तो अमृतमश्नुते इत्युक्ते विमुक्तो अमृतमश्नुते, विमुक्तो अमृतमश्नुते, विमुक्तो मृतमश्नुते न, विमुक्तो अमृतमश्नुते। एकवारमपि पठामः। गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान्, जन्म मृत्यु जरा दुःखैर् विमुक्तो मृतमश्नुते। गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान्, जन्म मृत्यु जरा दुःखैर्, जन्म मृत्यु जरा दुःखैर् विमुक्तो मृतमश्नुते। विमुक्तो अमृतमश्नुते। अश्नुते इति लिखितमस्ति अत्र, कुत्रचित् अश्नुते इति अस्ति। भवतु। इदानीं श्लोकं वयं पठितुं शक्नुमः। गुणानेतान् अतीत्य, गुणान् एतान् अतीत्य, त्रीणि पदानि सन्ति तत्र। गुणान् एतान् अतीत्य, गुणानेतान् अतीत्य त्रीन् देहि, त्रीन् देहि देहसमुद्भवान्, जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतमश्नुते। कथं भवति? जन्म मृत्यु जरा दुःखैः, जन्म मृत्यु जरा दुःखैः विमुक्तः अमृतम् अश्नुते। एवं वयं पदच्छेदं कर्तुं शक्नुमः। जन्म मृत्यु जरा दुःखैः विमुक्तः अमृतम् अश्नुते। अश्नुते इत्युक्ते प्राप्नोति इत्यर्थः। तस्मात् अश्नुते न अमृतम् अश्नुते इत्येव। अश्नुते इति तत्र श्लोके यत्र प्रिण्ट् कृतं तत्र तादृशरूपेण पठनीयम्। गुणान्, गुणानां समुदायः, पदार्थः,
गुणान् इत्युक्ते गुणानां समुदायः, एतान् इत्युक्ते एतान् गुणान् अतीत्य उल्लङ्घनं कृत्वा, इत्युक्ते सत्त्वरजस्तमो गुणानाम् अपि उल्लङ्घनं कृत्वा त्रीन् गुणत्रयं देहि पुरुषः, इत्युक्ते देहं यः स्वीकृतवान्, पुरुषः महिला इति न, तत्र देहि देहसमुद्भवान्, देहोत्पादनस्य कारणीभूतः, देहोत्पादनस्य कारणं किम्? गुणत्रयातीतः न सः, गुणत्रयाणाम् अनुसृतचिन्तनमेव अस्ति। तत्र सत्त्वगुणः चेत् सुखं प्राप्नोति, तादृशं जीवनं प्राप्नोति, रजोगुणः चेत् मनुष्यलोके प्राप्य कर्म करोति, अनन्तरं रजोगुणः भवति चेत् कृमिकीडादि भूत्वा तादृशयोनिषु जन्म प्राप्नोति। एतत् सर्वं पूर्वम् उक्तवन्तः। जन्म मृत्युजरा दुःखैः, तत्र किं किं भवति? उत्पत्ति, विनाशः, वार्धक्यम् इत्यादि दुःखानां विमुक्तः यः मुक्तः अस्ति, अमृतं परमानन्दम् अश्नुते, सः अमृतं प्राप्नोति। अमृतम् इत्युक्ते मृतं नास्ति, मरणं नास्ति, समापनं न भवति, सदा सर्वदा सः तद् प्राप्नोति। किं प्राप्नोति? आनन्दं प्राप्नोति, सन्तोषेण भवति, तस्य अनुग्रहीतं जीवनं भवति। कस्य? जन्म मृत्यु जरा दुःखैः, ततः सर्वस्थानतः अपि सः विमुक्तः भवति। यः यथार्थ ज्ञानं प्राप्नोति सः, तद् गुणत्रयातीतः भवेत् सः, तदेव अत्र वदति। पदानाम् अर्थम् अश्नुते, प्राप्नोति। इदानीं गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान्, जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। इदानीं तस्य अन्वयः, देहि देहसमुद्भवान् एतान् त्रीन् गुणान् अतीत्य जन्म मृत्युजरा दुःखैः विमुक्तः अमृतम् अश्नुते, सः अमृतं प्राप्नोति। कः? देहि। कदा? देहि देहसमुद्भवान् एतान् त्रीन् गुणान् अधीत्य जन्म मृत्युजरा दुःखैः विमुक्तः यदा भवति तदा अमृतम् अश्नुते। तात्पर्यं पश्यामः। गुणत्रयात्मकं मायारूपं पार्थिवलोकबन्धकं जन्म मृत्युजरा दुःखयुक्तं यः अतिरिच्य गच्छति सः अमृतत्वं नाम मोक्षं प्राप्नोति। सः मोक्षं प्राप्नोति इति वदति। कः मोक्षं प्राप्नोति? गुणत्रयात्मकं सत्त्वरजस्तमो गुणात्मकं मायास्वरूपं, तद् केन कारणेन भवति? माया कारणेनैव। पार्थिवलोकबन्धकं, तद् अस्मिन् लोके अस्माकं बन्धनं करोति। तदेव जन्म मृत्यु जरा दुःखयुक्तं, जन्म अथवा मृत्यु अथवा जरा इत्यादि सर्वस्यापि कारणं तदेव अस्ति। तत्सर्वं यः अतिरिच्य ततः अग्रे यः गच्छति सः अमृतत्वं, नित्यत्वम्, अमृतत्वं नाम किमस्ति? मोक्षं, परमात्मनि सः लयं प्राप्नोति इत्यर्थः। स्पष्टतया उक्तं किं प्राप्नोति, कदा प्राप्नोति, कथं प्राप्तव्यम् इति सर्वम् उक्तवन्तः। गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। कः अमृतमश्नुते? कः अमृतं प्राप्नोति इति उक्तवान्। भाष्ये भगवान् एकैकपदस्य कथं व्याख्यानं करोति इति पश्यामः। गुणान्
इत्युक्ते एतान् यथोक्तान् अतीत्य जीवः एव अतिक्रम्य मायोपाधिभूतान् त्रीन् अपि अतिक्रम्य इत्यर्थः। देही देहसमुद्भवान् देहोत्पत्ति बीजभूतान् देह उत्पत्ति तस्य कारणं किं तस्य बीजरूपेण किं भवति जन्म मृत्यु जरा दुःखैः जन्म च मृत्युः च जरा च दुःखानि च तैः जीवन् एव विमुक्तः सन् विद्वान् यः ज्ञानं प्राप्तवान् सः एव विद्वान् सः किं करोति अमृतम् अश्नुते अमृतं प्राप्नोति एवं मद्भावम् अधिगच्छति सः मम स्वरूपं मम भावम् अधिगच्छति इत्यर्थः। इत्युक्ते माया इत्यस्य कारणानि देहस्य उद्भवस्य कारणं किमस्ति गुणत्रयमस्ति तत् सर्वम् अतिरिच्य जीवमुक्तः यदा भवति तदा देही जीवात्मा जन्म मरण वार्धक्य दुःखादि सर्व स्थानतः अपि मुक्तः भवति ज्ञानदीप्तः सन् सः अमृतत्वं प्राप्नोति सः भगवतः भावम् एव प्राप्नोति सः भगवान् भविष्यति इत्यर्थः। तदेव शाङ्करभाष्ये तस्य विवरणं कृतमस्ति। जीवः एव गुणान् अतीत्य अमृतम् अश्नुते इति प्रश्नबीजं प्रतिलभ्य पुनः शाङ्करभाष्ये विवरणं करोति। जीवः एव इत्युक्ते यदा सः जीवति तदा एव गुणान् अतीत्य इत्युक्ते सत्वरजस्तमो गुणान् अतीत्य अमृतत्वं सः अनुभोक्तुं शक्नोति। इत्युक्ते जीवनसन्दर्भे एव सः अमृतत्वं प्राप्नोति इति यदा श्रुतवान् तदानीम् अर्जुनस्य संशयः जातः। तदानीम् अग्रिमश्लोके अर्जुनः तदेव प्रश्नं पृच्छति वयं पश्यामः। इत्युक्ते मरणानन्तरम् एव एतत् सर्वं प्राप्नोति इति तस्य चिन्तनमासीत् किन्तु जीवनसन्दर्भे एव गुणत्रयान् अतीत्य सः मोक्षं प्राप्नोति इति यदा श्रुतवान् तदा सः पृच्छति। अग्रिमश्लोके अस्ति कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतां त्रीन् गुणान् अधिवर्तते। कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतां स्त्रीन् गुणान् अतिवर्तते। पुनः मिलित्वा पठामः। कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतां त्रीन् गुणान् अतिवर्तते। पदच्छेदः प्रथम श्लोके कैर्लिङ्गैः स्त्रीन् इति एकपदं कृतमस्ति। कैः लिङ्गैः त्रीन् गुणान् एतान् अतीतः। पश्यतु 1 2 3 4 5 6 पदानि मिलित्वा समस्तपदं कृतवन्तः। कैर्लिङ्गैः स्त्रीन् गुणान् एतान् अतीतो तावत्पर्यन्तं। कैः लिङ्गैः त्रीन् गुणान् एतान् अतीतः भवति प्रभो किमाचारः किमाचारः इत्येव कथं चैतां स्त्रीन् गुणान् अतिवर्तते कथं च एतान् चैतां स्त्रीन् गुणान् अतिवर्तते इति अस्ति किल। तत्र च एतान्
च एतान् त्रीन् गुणान् अतिवर्तते च एतान् त्रीन् गुणान् अतिवर्तते सर्वाणि पदानि पठामि कैः लिङ्गैः त्रीन् गुणान् एतान् अतीतः भवति प्रभो किमाचारः कथं च एतान् त्रीन् गुणान् अतिवर्तते अर्जुनः पृच्छति अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतांस्त्रीन् गुणान् अतिवर्तते पदार्थः कैः लिङ्गैः इत्युक्ते लक्षणैः त्रीन् गुणान् इत्युक्ते सत्त्वरजस्तमो गुणाः एतान् अतीतः ततोपि उपरि यः गतवान् अतीतः पुरुषः भवति हे प्रभो इतः अतीताः इत्युक्ते त्रीन् गुणान् अपि अतिरिच्य अग्रे गतवन्तः तान् दृष्ट्वा कथम् अवगन्तुं शक्नुमः ते कीदृशाः भवन्ति ते कथं जीवनं कुर्वन्ति किमाचार कीदृशं भवति तेषाम् आचारः कीदृशं शकारमस्ति कीदृशं न यत्र यत्र अत्र प्रिंट मध्ये दोषः भवति तद् वदन् अस्मि भवन्तः तद् भवतां पुस्तके सम्यक् एव लिखन्तु किमाचारः कीदृशं शकारं शङ्कर कीदृशं भवति तेषाम् आचारं कथं च एतान् त्रीन् गुणान् अतिवर्तते अतीतं भवति कथं ते एतान् गुणान् अतीत्य अग्रे गच्छन्ति तान् कथम् अवगन्तुं शक्नोमि ते कीदृश आचारयुक्ताः भवन्ति तेषां जीवनं कथं भवति इत्यादि कार्याणि अर्जुनः पृच्छति एतत् श्रुत्वा अर्जुन उवाच किं कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणान् अतिवर्तते अन्वयः एतान् त्रीन् गुणान् अतीतः कैः लिङ्गैः भवति च किम् आचारः प्रभो कथम् एतान् त्रीन् गुणान् अतिवर्तते इति पृष्टवान् तात्पर्यं किमस्ति गुणत्रयातीतानां विषये भगवतः कथनं श्रुत्वा अर्जुनः प्रश्नत्रयं पृच्छति अत्र त्रयः प्रश्नाः सन्ति किं किं गुणत्रयातीतानां लक्षणं किं भवति तान् कथम् अहम् अवगच्छामि तेषां कैर्लिङ्गैः तेषां लक्षणं किं गुणत्रयातीतानां कीदृशाः आचाराः भवन्ति ते कथं जीवने आचरणं कुर्वन्ति कथं कश्चन गुणत्रयातीतावस्थां प्राप्नुवन्ति एकः कथं केन प्रकारेण गुणत्रयातीतावस्थां प्राप्तुं शक्नोति इति त्रिविध प्रश्नान् सः पृच्छति सामान्यतया वयम् अवगन्तुं शक्नुमः वयम् एतस्य शाङ्करभाष्यम् अपि पश्यामः कैः लिङ्गैः लिङ्गैः इत्युक्ते आचार्येण दत्तमस्ति सम्यक् चिह्नैः त्रीन् एतान् व्याख्यातान् गुणान् अतीतः अतिक्रान्तो भवति प्रभो ते कीदृशाः भवन्ति तेषां लक्षणं किम् आचारः कः अस्य आचारः इति किमाचारः किम् आचारः इति किमाचारः इति अत्र दत्तमस्ति किल गुणत्रयातीतानां कीदृशाः आचाराः भवन्ति तदेव वयं तात्पर्ये
तस्य सरलरूपेण तदेव लिखितवन्तः सन्ति। तस्य आचारः कीदृशः भवति, कथं केन प्रकारेण एतान् त्रीन् गुणान् अतिवर्तते अतीत्य वर्तते ते इतोपि अग्रे कथं कश्चन गुणत्रयातीतावस्थां प्राप्नुवन्ति, एतत्त्रयमपि अतिक्रम्य सः कथं तिष्ठति इति शाङ्करभाष्ये। अनन्तरम् अपि भाष्ये अस्ति गुणातीतस्य लक्षणं गुणातीतत्वोपायं च अर्जुनेन पृष्टः अस्मिन् श्लोके प्रश्नद्वयार्थं प्रतिवचनं भगवान् उवाच यत् तावत् कैः लिङ्गैः युक्तो गुणातीतो भवति इति तत् शृणु। अग्रिम श्लोके 22तम श्लोके भगवान् अर्जुनस्य प्रश्नस्य उत्तरं वदति। कस्य उत्तरं वदति? गुणातीतस्य लक्षणं गुणातीतत्व उपायं च अर्जुनेन पृष्टः। एतद् अर्जुनः पृष्टवान् खलु। अस्मिन् श्लोके प्रश्नद्वयार्थं तत्र द्विविध प्रश्नानामपि प्रतिवचनं भगवान् उवाच अग्रिमश्लोके इति शङ्करभाष्ये वदति। यत् तावत् कैः लिङ्गैः युक्तो गुणातीतो भवति इति तद् शृणु। इत्युक्ते गुणत्रयातीतानां लक्षणं कथं भवति इति अहं वदामि, भवान् शृणोतु इति अग्रिमः श्लोकः अस्ति। तद् वयम् अग्रिमवर्गे पठामः। प्रकाशं च प्रवृत्तिं च मोक्षमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। तद् विवरणं कर्तुम् इदानीं समयः न भवति, तस्मात् 21तमश्लोके वयम् अद्य समापयामः। अद्य वयं पठितवन्तः तान् श्लोकान् पुनः अपि भवन्तः यूट्यूब् पुनः भवन्तः शृण्वन्तु। पुनः पुनः शृणुमः चेदेव वयम् अर्थम् अवगन्तुं शक्नुमः। शाङ्करभाष्ये यद् उक्तमस्ति तदपि वयं मध्ये वदामः इति कारणेन वयं साक्षात् अवगन्तुं न शक्नुमः। तदा किञ्चित् कष्टं भवति। तत्र विद्यमानानि पदानि वयम् उपयोगं कुर्मः खलु, तेन कारणेन वयम् अवगन्तुं शक्नुमः। नो चेत् वयं पुनः पुनः पठामः चेत् सरलतया सर्वैः अपि वयम् अवगन्तुं शक्नुमः। तस्मात् यद् अत्र वयं पठितवन्तः तत् पठामः। तदनन्तरं शाङ्करभाष्ये यदुक्तमस्ति तद् वयं वदामः, तदपि वयं पुनः पुनः शृणुमः। तदा एव तत्र विद्यमानपदानाम् अर्थावगमनं भवति। किञ्चित् तत्र परिचययुक्तपदानि न भवन्ति किल, तेन कारणेन काठिन्यम् इव भाति। तस्मात् तानि पदानि पुनः पुनः शृणुमः चेत् सरलतया वयम् अवगन्तुं शक्नुमः। तदा शाङ्करभाष्यम् अपि एतेन सह वयं सम्यक् पठितुं शक्नुमः। महान् सन्तोषः। बहुदिनानन्तरं वयं वर्गस्य चालनमध्ये कृतवन्तः, तदापि सर्वे सन्ति। उत्तमम्। धन्यवादः जी, नमस्ते। धन्यवादः महोदय। धन्यवादाः। धन्यवादाः महोदय। धन्यवादाः। सर्वान् अपि अग्रे ये ये वर्गे आसन् तान् पुनः भवन्तः अपि सूचयन्तु। ते अपि आगन्तुं शक्नुवन्ति। इत्युक्ते 14 अध्यायः इदानीं क्लास् द्वयमेव भवति, तदा समापनं भवति। तदनन्तरं 15 इत्युक्ते सरलः अध्यायः अस्ति। बहवः प्रथमतया तद् पठन्ति, पुरुषोत्तमयोगः। सरलं किमपि न, तथापि तत् बहवः प्रथमतया पठन्ति अथवा भोजनसमये तस्य पारायणं कुर्वन्ति, तस्य उपयोगाय भवति। तस्मात् भवन्तः
तत् यदा तस्य आरम्भः भवति वयं नूतनान् अपि अत्र योजयितुं शक्नुमः। सर्वेषाम् उपयोगः भवतु। भवन्तः पुनः पुनः कृपया यूट्यूब् मध्ये एतत् शृणोतु। एकवार श्रवणेन शाङ्करभाष्यस्य साक्षात् अर्थावगमनं कष्टमस्ति। तस्मात् अहं शाङ्करभाष्ये यत् उक्तं तत् पठन् अस्मि। तदनन्तरम् अस्माकं रीत्या तस्य विवरणमपि करोमि, किन्तु भवतां मनसि अपि नूतन नूतन चिन्तनानि आगच्छन्ति यदा श्रवणसमये, तदा अग्रे भवताम् उत्तमबोधः भवति। सर्वेषां प्रणामः। धन्यवादः महोदय। नागराज वदामि। नागराजजी, अहं श्रुतवान्। वेल्कम् बैक महोदय। We miss you गुरुजी, we miss you. वेल्कम् बैक। अहं भवतां सर्वेषां शिष्यः अथवा भवतां सर्वेषां पुत्रस्य प्रायः एव मम अस्ति। तस्मात् नमस्ते महोदय। नमस्ते नमस्ते, धन्यवादः, शुभदिनं। नमस्ते, धन्यवादः, शुभदिनं।